श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धेशेनाभिताम्रेण रराजसमहाकपिः स्निग्धेशेनाभिताम्रेण रराजसमहाकपिः महता दारितेनेव गिरिर्गैरिकधातुना महता दारितेनेव गिरिर्गैरिकधातुना स्निग्धेशेनाभिताम्रेण रराजसमहाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुः जीमूत इव गर्जति कक्षान्तरगतो वायुः जीमूत इव गर्जति तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुः जीमूत इव गर्जति खेयथा निपतन्तुल्का ह्युत्तरान्ताद्विनिसृता खेयथा निपतन्तुल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः दृश्यते सानुबन्धा च
तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशो पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः व्यायतः शुशुभे कपिः पतत्पतङ्गसङ्काशो पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः प्रवृत्त इव मातङ्गः कक्षया बध्यमानया कक्षया बध्यमानया प्रवृद्ध इव मातङ्गः प्रवृत्त इव मातङ्गः कक्षया बध्यमानया कक्षया बध्यमानया पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृत्त इव मातङ्गः कक्षया बध्यमानया उपरिष्टात् शरीरेण उपरिष्टा शरीरेण छायया चावगाढया छायया चावगाढया उपरिष्टात् शरीरेण उपरिष्टा शरीरेण छावया चावगाढया छायया चावगाढया सागरे मारुताविष्टा सागरे मारुताविष्टा नौरिवासीत् तदा कपिः नौरिवासी तदा कपिः सागरे मारुताविष्टा सागरे मारुताविष्टा नौरिवासीत् तदा कपिः नौरिवासी तदा कपिः उपरिष्टा शरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासी तदा कपिः यं यं देशं समुद्रस्य यं यं देशं समुद्रस्य जगामस महाकपिः जगामस महाकपिः यं यं देशं समुद्रस्य यं यं देशं समुद्रस्य जगामस महाकपिः जगामस महाकपिः सा सा तस्योरुवेगेन सा तस्योर्वेगेन सोन्माद इव लक्ष्यते सोन्माद इव लक्ष्यते सा सा तस्योरुवेगेन सा तस्योर्वेगेन सोन्माद इव लक्ष्यते सोन्माद इव लक्ष्यते स तस्य देशं समुद्रस्य जगामस महाकपिः स तस्योर्वेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिमालानां सागरस्योर्मिमालानाम् उरसा शैलवर्ष्मणा पुरसा शैलवर्ष्मणा सागरस्योर्मिमालानां सागरस्योर्मिमालानाम् उरसा शैलवर्ष्मणा पुरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः अभिघ्नंस्तु महावेगः कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः अभिघ्नंस्तु महावेगः अभिघ्नंस्तु महावेगः कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः सागरस्योर्मिमालानाम् उरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः कुप्लुवे स महाकपिः कपिवातश्च बलवान् कपिवातश्च बलवान् मेघवातश्च निःसृतः मेघवातश्च निःसृतः कपिवातश्च बलवान् कपिवातश्च बलवान् मेघवातश्च निःसृतः मेघवातश्च निःसृतः सागरं भीमनिर्घोषम् सागरं भीमनिर्घोषम् कम्पयामास तुर्भृशम् कम्पयामास दुर्भृशम् सागरं भीमनिर्घोषम् सागरं भीमनिर्घोषम् कम्पयामास तुर्भृशम् कम्पयामास दुर्भृशम् कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषम् कम्पयामास दुर्भृशम् विकर्षन् ऊर्मिजालानि
विकर्षन् ऊर्मिजालानि बृहन्ति लवणाम्भसः बृहन्ति लवणाम्भसः विकर्षन्नूर्मिजालानि विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसः बृहन्ति लवणाम्भसः पुप्लुवे कपिशार्दूलो पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी विकिरन्निव रोदसी पुप्लुवे कपिशार्दूलो पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी विकिरन्निव रोदसी विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसः पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दर सङ्काशात् मेरुमन्दर सङ्काशात् उद्गतान् समहार्णवे उद्गतान् समहार्णवे मेरुमन्दर सङ्काशात् मेरुमन्दर सङ्काशात् उद्गतान् समहार्णवे उद्गतान् समहार्णवे अत्यक्रामन् महावेगः अत्यक्रामन् महावेगः तरङ्गान् गणयन्निव तरङ्गान् गणयन्निव अत्यक्रामन् महावेगः अत्यक्रामन् महावेगः तरङ्गान् गणयन्निव तरङ्गान् गणयन्निव मेरुमन्दर सङ्काशान् उद्गतान् समहार्णवे अत्यक्रामन् महावेगः तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतम् तस्य वेगसमुद्धूतम् जलं सजदलं तदा जलं सजलतं तदा तस्य वेगसमुद्धूतम् तस्य वेगसमुद्धूतम् जलं सजलदं तदा जलं सजलतं तदा अम्बरस्थं विबभ्राज अम्बरस्थं विबभ्राज शारदाभ्रमिवाततम् शारदाभ्रमिवाततम् अम्बरस्थं विबभ्राज अम्बरस्थं विबभ्राज शारदाभ्रमिवाततम् शारदाभ्रमिवाततम् तस्य वेगसमुद्धूतम् जलं सजलतं तदा अम्बरस्थं विबभ्राज शारदाभ्रमिवाततम् तिमिनक्रजशाकूर्मा तिमिनग्रजशाकूर्मा दृश्यन्ते विवृतास्तदा दृश्यन्ते विवृता सदा तिमिनक्रजशाकूर्मा तिमिनग्रजशाकूर्मा दृश्यन्ते विवृतास्तदा दृश्यन्ते विवृता सदा वस्त्रापकर्षणेनेव वस्त्रापकर्षणेनैव शरीराणि शरीरिणाम् शरीराणि शरीरिणाम् वस्त्रापकर्षणेनेव वस्त्रापकर्षणेनैव शरीराणि शरीरिणाम् शरीराणि शरीरिणाम् तिमिनग्रजशाकूर्मा दृश्यन्ते विवृता सदा वस्त्रापकर्षणेनैव शरीराणि शरीरिणाम् प्लवमानं समीक्ष्याथ प्लवमानं समीक्ष्यात भुजङ्गा सागरालयाः भुजङ्गा सागरालयाः प्लवमानं समीक्ष्याथ प्लवमानं समीक्ष्यात भुजङ्गा सागरालयाः भुजङ्गा सागरालयाः व्योम्नितं कपिशार्दूलम् व्योम्नितं कपिशार्दूलम् सुपर्ण इति मे निरे सुवर्ण इति मे निरे व्योम्नितं कपिशार्दूलम् व्योम्नितं कपिशार्दूलम् सुपर्ण इति मे निरे सुवर्ण इति मे निरे प्लवमानं समीक्ष्यात भुजङ्गा सागरालयाः व्योम्नितं कपिशार्दूलम् सुपर्ण इति मे निरे दशयोजन विस्तीर्णा दशयोजन विस्तीर्णा 30 योजनमायता 30 योजनमायता दशयोजन
विस्तीर्णा दशयोजनविस्तीर्णा त्रिंशद्योजनमायता 30 योजनमायता छाया वानरसिंहस्य छाया वानरसिंहस्य जले चारुतराभवत् जले चारुतराभवत् छाया वानरसिंहस्य छाया वानरसिंहस्य जले चारुतराभवत् जले चारुतराभवत् 10 योजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी वायुपुत्रानुगामिनी श्वेताभ्रघनराजीव श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया तस्य सा शुशुभे छाया वितता लवणाम्भसि विदता लवणाम्बसि तस्य सा शुशुभे छाया तस्य सा शुशुभे छाया वितता लवणाम्भसि विदता लवणाम्बसि श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया विदता लवणाम्बसि शुशुभे स महातेजा शुशुभे स महातेजा महाकायो महाकपिः महाकायो महाकविः शुशुभे स महातेजा शुशुभे स महातेजा महाकायो महाकपिः महाकायो महाकविः वायुमार्गे निरालम्बे वायुमार्गे निरालम्बे पक्षवानिव पर्वतः पक्षवानिव पर्वतः वायुमार्गे निरालम्बे वायुमार्गे निरालम्बे पक्षवानिव पर्वतः पक्षवानिव पर्वतः शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् येनासौ याति बलवान् वेगेन कपिकुञ्जरः वेगेन कविकुञ्जरः येनासौ याति बलवान् येनासौ याति बलवान् वेगेन कपिकुञ्जरः वेगेन कविकुञ्जरः तेन मार्गेण सहसा तेन मार्गेण सहसा द्रोणीकृत इवार्णवः द्रोणीकृत इवार्णवः तेन मार्गेण सहसा तेन मार्गेण सहसा द्रोणीकृत इवार्णवः द्रोणीकृत इवार्णवः येनासौ याति बलवान् वेगेन कविकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानाम् आपाते पक्षिसङ्गानाम् पक्षिराज इवा बभौ पक्षिराज इवा प्रभौ आपाते पक्षिसङ्घानाम् आपाते पक्षिसङ्गानाम् पक्षिराज इवा बभौ पक्षिराज इवा बभौ हनुमान् मेघजालानि हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रकर्षन् मारुतो यथा हनुमान् मेघजालानि हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रकर्षन् मारुतो यथा आपाते पक्षिसङ्गानाम् पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रविशन्नभ्रजालानि प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः निष्पतंश्च पुनः पुनः प्रविशन्नभ्रजालानि प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते चन्द्रमा इव लक्ष्यते प्रच्छन्नश्च प्रकाशश्च
प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते चन्द्रमा इव लक्ष्यते प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डरारुणवर्णानि पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च नीलमाञ्जिष्टकानि च पाण्डरारुणवर्णानि पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि कविना कृष्यमाणानि महाभ्राणि चकाशिरे महाभ्राणि चकाशिरे कपिना कृष्यमाणानि कविना कृष्यमाणानि महाभ्राणि चकाशिरे महाभ्राणि चकाशिरे पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च कविना कृष्यमाणानि महाभ्राणि चकाशिरे प्लवमानं तु तं दृष्ट्वा प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा प्लवगं तदा प्लवमानं तु तं दृष्ट्वा प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा प्लवगं त्वरितं तदा ववृषु पुष्पवर्षाणि ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः देवगन्धर्वचारणाः ववृषु पुष्पवर्षाणि ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः देवगन्धर्वचारणाः प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः ततापनहितं सूर्यः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् प्लवन्तं वानरेश्वरम् ततापनहितं सूर्यः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् प्लवन्तं वानरेश्वरम् सिषेवे च तदा वायु शिशेवे च तदा वायु रामकार्यार्थसिद्धये रामकार्यार्थसिद्धये सिषेवे च तदा वायु शिशेवे च तदा वायु रामकार्यार्थसिद्धये रामकार्यार्थसिद्धये ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् शिशेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुवुश्चैनम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहाय सा प्लवमानं विहाय सा ऋषयस्तुष्टुवुश्चैनम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहाय सा प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् प्रशंसन्तो महौजसम् जगृश्चुद्देवगन्धर्वाः जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् प्रशंसन्तो महौजसम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् नागाश्च तुष्टुवोर्यक्षा नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः रक्षांसि विबुधा खगाः नागाश्च तुष्टुवोर्यक्षा नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः रक्षांसि विबुधा खगाः प्रेक्ष्याकाशे कपिवरम् प्रेक्ष्याकाशे कविवरम् सहसा विगतक्लमम् सहसा विगतक्लमम् प्रेक्ष्याकाशे कपिवरम् प्रेक्ष्याकाशे कविवरम् सहसा विगतक्लमम् सहसा विगतक्लमम् नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः प्रेक्ष्याकाशे कविवरम् सहसा
विगतक्लमम् तस्मिन् प्लवगशार्दूले तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति प्लवमाने हनुमति तस्मिन् प्लवगशार्दूले तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति प्लवमाने हनुमति इक्ष्वाकुकुलमानार्थी इक्ष्वाकुकुलमानाति चिन्तयामास सागरः चिन्तयामास सागरः इक्ष्वाकुकुलमानार्थी इक्ष्वाकुकुलमानाति चिन्तयामास सागरः चिन्तयामास सागरः तस्मिन् प्लवगशार्दूले प्लवमाने हनुमति इक्ष्वाकुकुलमानाति चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः यदि नाहं हनुमतः साहाय्यं वानरेन्द्रस्य साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः यदि नाहं हनुमतः करिष्यामि भविष्यामि करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् सर्ववाचो विवक्षताम् करिष्यामि भविष्यामि करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् सर्ववाचो विवक्षताम् साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमतः करिष्यामि भविष्यामि सर्ववाचो विवक्षताम् अहमिक्ष्वाकुनाथेन अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः सगरेण विवर्धितः अहमिक्ष्वाकुनाथेन अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायम् इक्ष्वाकुसचिवश्चायम् नावसेदितुमर्हति नावसीदितुमर्हति इक्ष्वाकुसचिवश्चायम् इक्ष्वाकुसचिवश्चायम् नावसेदितुमर्हति नावसीदितुमर्हति अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायम् नावसीदितुमर्हति तथा मया विधातव्यम् तथा मया विधातव्यम् विश्रमेत यथा कपिः विश्रमेत यथा कपिः तथा मया विधातव्यम् तथा मया विधातव्यम् विश्रमेत यथा कपिः विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति सुखेनाधिपतिष्यति शेषं च मयि विश्रान्तः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति सुखेनाधिपतिष्यति तथा मया विधातव्यम् विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखेनाधिपतिष्यति।